नमस्ते। भविष्यत् भारतस्य इति यः अस्ति इतिहासे इत्यस्यां व्याख्यामालायां भवतां समेषां पुनः स्वागतम्। श्रीमद् वाल्मीकिरामायणस्य सुन्दरकाण्डात् जीवनोपयोगिनः विषयान् ज्ञातुं यतमानाः वर्तन्ते। समुद्रलङ्घनादारभ्य लङ्कापुर्याः अन्तःप्रवेशपर्यन्तम् अनुमतः कर्मभिः अन्यैश्च विविधैः अंशैः अस्माभिः एतावता अनेके विषयाः ज्ञाताः। अधुना तस्मिन्नेव पथि अग्रे सरामः। हनुमान् लङ्कादेवीं जित्वा नगर्याः अन्ते प्रविष्टवान्। तस्य प्रवेशविषये अद्वारेण महावीर्यः प्राकारमवपुप्लुवे इति चक्रे तपादं सव्यं च शत्रूणां सतुमूर्धनि इति च आभ्यां पद्याभ्याम् अद्वारेण सव्यं पादं कृत्वा लङ्कां प्रविष्टवान् इति महर्षिणा वाल्मीकिना वर्ण्यमानसमये एव परम्परया कश्चन धर्मशास्त्रविषयकः उपदेशः अस्मभ्यं लभ्यते। कः सः इति चेत् उच्यते, ग्रामं वा नगरं वापि पत्तनं वा परस्य हि विशेषात् समये सौम्य न द्वारेण विशेन् नृपः इति स्मृत्यनुसारम् अद्वारेण विशन्त्येव बुद्धिमन्तो नृपोर्गृहम् इति स्मृत्यनुगुणम् अद्वारेण प्रविशेत् शत्रुविनाशाय इति स्मृत्यनुसारञ्च परस्य विशिष्य शत्रोः ग्रामे नगरे गृहे वा प्रवेशकरणसमये द्वारेण न गन्तव्यम्। कथञ्चिदपि रावणः उद्बोधनं न शृणुयात् इति ज्ञात्वा विधिवशात् वा हनुमान् धूतः सन्नपि अद्वारेण प्रविष्टवान्। किञ्च अग्रे लङ्कायां प्रथमं सव्यं पादं चकार इति सव्यपादनिक्षेपोऽपि अन्यम् अंशं बोधयति। तद्यथा प्रयाणकाले च गृहप्रवेशे विवाहकालेऽपि च दक्षिणाङ्घ्रिं कृत्वाग्रतः शत्रुपुरप्रवेशे वामं निदद्याच्चरणं नृपालः इति स्मृतिवचनं च मनसि ध्येयम्। प्रयाणसमये नूतनगृहप्रवेशकाले विवाहानन्तरं गृहप्रवेशकाले विशिष्य वधूः च दक्षिणपादं निक्षिप्य प्रवेशः करणीयः। किञ्च शत्रुपुरप्रवेशसमये वामं पादं निक्षिप्य गच्छेत्, यतः स एव पादः शत्रूणां मूर्धन्येव विक्षिप्त इव स्यात्, शत्रोः पराजयमपि यच्छेत् इति स्मृतिग्रन्थाः। एवञ्च आगामिनं युद्धं मनसि निधाय वा विधिवशात् वा हनुमान् अद्वारेण सव्यं पादं निक्षिप्य लङ्कापुरीं प्रविष्टवान् इति ज्ञायते। अस्मिन् सन्दर्भे अस्माभिः अन्यः विषयः स्मर्तव्यः, यश्च याज्ञवल्क्येन प्रोक्तः नाचक्षीत धयन्तीं गां नाद्वारेण विशेत् क्वचित् इति। अस्मात् स्वगृहे स्वनगरे वा प्रवेशकरणसमये अद्वारेण न गच्छेत्, द्वारेणैव गच्छेत्, तत्रापि दक्षिणाङ्घ्रिम् आदौ निक्षिप्य प्रविशेत् इति ज्ञेयम्। अस्तु, अधुना किञ्चित् अन्यं विषयं ज्ञातुं प्रयतामहे। द्वितीयसर्गादारभ्य हनुमतः लङ्कापुरीप्रवेशवर्णनेन सह लङ्कायाः वर्णनमपि उपलभ्यते। तस्मात् प्राकृतिकं कञ्चन विषयं जानीमो वा? कश्च सः प्राकृतिकः विषयः इति चेत् एकस्य नगरस्य वा एकायाः पुर्याः वा आकारविषये। तदात्वे नगरनिर्माणं कथमासीत् इति येभिः
वर्णनैः ज्ञातुं शक्नुमः। इमानि वर्णनानि आधारीकृत्यैव पश्चात् अस्माकं स्मृतिग्रन्थकाराः स्वीयग्रन्थेषु नगरस्य निर्माणे के के अंशाः अवधेयाः इति प्रत्यपादयन् तद्विषये किञ्चिदिह उच्यते। द्वितीयसर्गे त्रिकूटस्य तटे स्थित्वा हनुमान् लङ्कां ददर्श इत्युक्तमासीत्। तदा आरभ्य रावणान्तपुरप्रवेशपर्यन्तं कीदृशी आसीत् सा पुरी इति वर्णयति आदिकविः। स तस्मिन्नचले तिष्ठन् वनान्युपवनानि च स नगाग्रे स्थितां लङ्कां ददर्श पवनात्मजः इति अस्मादारभ्य एकस्याः पुर्याः सीमा कथं स्यात्, पुर्याः अन्ते प्रसादाः, भवनानि, उद्यानानि, वापीश्च कीदृशरूपेण स्युः इति लङ्कायाः वर्णनेन अस्मभ्यं बोधयति। तदत्र संक्षेपेण उच्यते। पुर्याः बहिः अर्थात् सीमाप्रदेशे सरलकोविदारादयः उन्नताः वृक्षाः आसन्। क्वचित् पुष्पवृक्षाः, क्वचिच्च कण्टकवृक्षाश्च आसन्। क्वचित् स्वतः एव जातवृक्षसमूहः, क्वचित् स्थापितवृक्षसमूहश्च आसीत्। एवं महान् समुद्रः सीम्नि आसीत् इति तु ज्ञातपूर्व एव। पुर्याः अन्ते च अंसाद्युपेताः वापीः आसन्। क्रीडनयोग्याः विविधाः जलाशयाः, रम्याणि उद्यानानि च आसन् इति वर्णयति। अस्तु, अनेन किम् इति पृष्टे पूर्वोक्तरीत्या एतान् विषयान् मनसि निधाय एव अस्माकं स्मृतिशास्त्रग्रन्थकाराः आदर्शनगरं कथं स्यात् इति स्वग्रन्थेषु सुष्ठु प्रतिपादितवन्तः। अस्मिन् विषये सर्वेषां बुद्धौ सर्वतः आदौ आचार्यः कौटिल्य एव स्मृतिपथे आगच्छेत्। आचार्यः कौटिल्यः स्वीये अर्थशास्त्रे आदर्शनगरस्य प्रत्येकमपि अङ्गं कथं भवेत् इति सुष्ठु प्रतिपादयति। तदत्र संक्षेपेण उच्यते। अर्थशास्त्रस्य अध्यक्षप्रचराख्ये द्वितीये अधिकरणे जनपदनिवेशाख्ये विचारे इमे विषयाः प्रतिपादिताः वर्तन्ते। नदी, शैल, वन, गृष्टि, दरी, सेतुबन्ध, शाल्मली, शमी, क्षीरवृक्षान् अन्तेषु सीम्नां स्थापयेत् इति तेषां वचनम्। तदर्थः सीम्नाम् अन्तेषु सीमारक्षणार्थं नदी, शिलाकूटः, वनं, बदरा नाम ओषधिः कश्चन वृक्षविशेषो वा, दरी, सेतुबन्धः, चिरकालस्थायिनः वृक्षाः इति एतान् स्थापयेत्। तद्रीत्या पश्यन्तु, लङ्कायाः परितः नानाविधाः उन्नतवृक्षाः, पुष्पवृक्षाः, जलस्थानानि इति एतानि सीमारक्षार्थम् आसन् इति ज्ञायते। किञ्च अग्रे ब्रवीति एकस्य ग्रामस्य उपभोगः चतुःप्रकारेण ज्ञेयः इति। क्षेत्रेण, वास्तुना, गोप्रचारतया, देवतास्थान आराम तटाकरथ्या उदपानादिभिश्च इति। क्षेत्रशब्देन कृषिकार्यं विवक्षितम्। वास्तुशब्देन वास्त्वाधारिताः प्रासाद भवनादयः निर्दिश्यन्ते। गोप्रचारशब्देन पशूनामपि उचितानि स्थानानि भवेयुः इति निर्दिश्यते। अन्ते च कानिचन दैविक बौद्धिक स्थानान्यपि भवेयुः इति वदति। देवतास्थानं नाम मन्दिराणि,
आरामो नाम उद्यानं तटाकं तथ्याशब्देन वीतयः विवक्षिताः उदपानशब्देन कूपादयः लघुजलाशयाः विवक्षिताः इत्थं प्रकारेण कृषिसौकर्यार्थम् उषितुं प्राणिनां सौकर्यार्थं दैविकभौगिकोपभोगार्थञ्च स्थानानि सम्यक् विभज्य कर्तव्यानि भवन्ति इति सूचयति। एवम् अनेके विषयाः स्थूलदृष्ट्या सूक्ष्मदृष्ट्या च निरीक्ष्य ज्ञेयाः वर्तन्ते। किञ्च ग्रामो नगरं गृहं वा भवतु तस्य निर्माणप्रक्रियायां नूनम् इमे विषयाः स्मर्तव्याः। अनेन प्राकृतिकदुर्घटनास्वपि नगरस्य वा नगरवासिनां कापि क्षतिः न भवति। एवमुक्ते केचन परमोत्साहिनः झटित्येव इमे विषयाः पुरातनाः अद्यत्वेनोपयोक्तुं शक्याः इति वदेयुः। तेषां महाशयानाम् इदमेव समाधानं यत् अद्यत्वे न केवलं भारते अपि च विदेशेषु इमान् विधीन् अनुसृत्यैव कानिचन नगराणि केचन ग्रामाश्च निर्मिताः वर्तन्ते। तेषु प्राकृतिकदुर्घटनास्वपि जनपदस्य वा जनस्य न कापि क्षतिः सम्भवति इति स्मर्तव्यम्। किञ्च इदमपि ज्ञेयं यत् भूमिः इयं न केवलम् अस्मत्कृते। चिन्तयन्तु। धन्यवादाः। पुनर्मिलामः।